श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं रोगाणुत्पादनीयमध्यायः। श्लोकः जृम्भायाक्षववद्रोगा सर्वश्चानिलजिद्विधिः। समासः अनिलजित् अनिलं जयति इति अनिलजित्। सन्धिः क्षववद्रोगाः क्षववत् प्लस् रोगाः जस्त्वसन्धि जलां जशोन्ते। सर्वश्च सर्वः प्लश्च विसर्गसन्धि विसर्जनीयस्य सह श्चुत्वसन्धि स्तोः श्चुना श्चुः। चानिलजित् च प्लस् अनिलजित् सवर्णदीर्घसन्धि अकः सवर्णे दीर्घः। अनिलजित् विधिः अनिलजित् प्लस् विधिः जस्त्वसन्धि जलां जशोन्ते। अन्तलिङ्गविभक्तिवचनानि जृम्भायाः आकारान्त स्त्रीलिङ्ग षष्ठी विभक्ति एकवचनं। क्षववद्रोगाः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति बहुवचनं। विधिः इकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। सर्वः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। अनिलजित् तकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। पदार्थः जृम्भायागा of yawning. Kshavavат like sneezing. Rogaha diseases. Sarvaha all. Cha and. Anilajit that which pacifies. Vidihi procedures. Anvayaha जृम्भायागा रोधात् क्षववत् रोगाः भवन्ति तत्र सर्वः अनिलजिद्विधिः च हितः। अर्थः The suppression of yawning produces similar symptoms to that of suppression of sneezing. Vata balancing activities or treatment should be given. धन्यवादः।